ब्रह्माण्डपुराणोक्तं शनैश्चराष्टकं। दशरथ उवाच पूर्णोऽन्तको रौद्रमयोऽत बभ्रुः कृष्णः शनिपिङ्गलमन्दसौरिः नित्यस्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्राः गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरे नरेन्द्राः पशवो मृगेन्द्रा वन्यश्च एकीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैरवैर्माशगुडान्नदानैः लोहेन नीलाम्बरदानतोः प्रीणाति मन्तेर्जलवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागशूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशः स्वगृहं प्रविष्टः तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। षष्ठः स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्वेदः साममूर्तिः तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रयतं प्रभाते नित्यं सुपुत्रैः कुलबान्धवैश्च पठेत्तु सौख्यं भुवि भोगियुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिम्बलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरीशनेश्वरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय पठेत् शनैश्चरः कृतः पीडा न काचित् भविष्यति इति श्री ब्रह्माण्डपुराणोक्तं शनैश्चराष्टकं सम्पूर्णम्।